ओम श्री गोदावरी देविये नमः। गोदावरी नित्य हारती। ओ सूर्योदय समयान गोदावरी स्नानमाचरिंची आ गोदावरी तल्लिनी स्मरिंचुकुंटुन्नारु ओ गुरुवुगारु। रेवातीरे तपः क्रियात् मरणं जाह्नवी तटे दानं दद्यात् कुरुक्षेत्रे गौतम्यां तृतयं वरं कुरु। नर्मदा नदी तीरंलो तपस्सु चेसिन विशेष फलितं, गंगा नदी तीरान शरीरान्नि वदिलिन विशेष फलितं, कुरुक्षेत्रंलो दानं चेसिन विशेष फलितं, ई मूडु फलितालनु मिंचिन मूडु रेट्ल फलितं ई गोदावरिलो स्नानमाचरिंचडं वल्ल कलुगुतुंदि। ఈ సప్త గోదావరికి సప్త ఋషులే ప్రతీకలై నిత్యహారతినిస్తున్నారు। कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत पानश्रृण्वन्नोतिभिः शिरसागमम्। समस्ता सुखिनो भवन्तु शतमानं भवति सदा यः पुरुषस्य देन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। ॐ शान्तिः शान्तिः शान्तिः।